सोऽयं देवदत्तः इति प्रतिविज्ञायाम् इदं रडितम् इति भ्रमे च पूर्ववर्त्यंशे इन्द्रियसन्निकर्षजन्यत्वमस्ति इति कृत्वा प्रत्यक्षत्वम् अङ्गीक्रियते। अतः इन्द्रियसन्निकर्ष अभावेपि प्रतिविज्ञायां तत्तांशः भासते। तथैव इदं रडितमिति भ्रमेपि रडितांशः इन्द्रियसन्निकर्ष अभावेपि भासते। अथवा यदि सन्निकर्षः आवश्यकः इत्युच्यते तर्हि संस्कारः स्मृतिर्वा सन्निकर्षः। सोऽयं देवदत्तः इत्याकारकप्रतिविज्ञायां तत्तांशभानं प्रति संस्कारः सन्निकर्षः। इदं रडितमिति भ्रमे रडितभानं प्रति स्मृतिः सन्निकर्षः। अथवा उभयत्रापि तत्तांशे संस्कारो वा तत्तांशे स्मृतिर्वा सन्निकर्षः। इदं रडितमिति भ्रमे रडितांशे संस्कारो वा स्मृतिर्वा सन्निकर्षः। अयमेव ज्ञानलक्षणप्रत्यासत्तिः इति उच्यते अस्माभिः। तस्मात् सन्निकर्षजन्यत्वमस्ति इति सर्वांशे प्रत्यक्षत्वमेव। न च रडितत्वप्रत्यक्षे संयुक्तसमवायस्य प्रत्यासत्तित्वेन हेतुत्वात् तं विना न तत् इति वाच्यम्। तत्र इदं रडितमिति इत्याकारकं भ्रमात्मकं यत् प्रत्यक्षमस्ति तत् इदमर्थश्यकं रडितत्वप्रकारकं च भवति। अत्र रडितत्वभानं प्रति संयुक्तसमवायसन्निकर्षः। यदा सत्यरडितस्थले इदं रडितमित्याकारकविशिष्टप्रत्यक्षे इदमर्थभानं प्रति चक्षुस्संयोगः कारणं, रडितत्वभानं प्रति चक्षुस्संयुक्तसमवायः कारणं। चक्षुस्संयुक्ते रडिते रडितत्वस्य समवायात्। एवञ्च रडितत्वप्रकारकप्रत्यक्षं प्रति रडितत्वे चक्षुस्संयुक्तसमवायः अपेक्षितः। तद्वत् भ्रमे इदमर्थशुक्तौ रडितत्वं यदि प्रकारतया भासते, भ्रमात्मकप्रत्यक्षे प्रकारतया भासते इत्युच्यते तर्हि रजतत्वे चक्षुस्संयुक्तसमवायः आवश्यकः। चक्षुस्संयुक्तं तु चक्षुस्संयुक्ता शुक्तिरेव, तत्समवायः रजतत्वे नास्ति इति संयुक्तसमवायरूपसन्निकर्षं विना कथं वा रजतत्वं प्रकारतया विषयो भवेत्। तत्र समाधत्ते प्रत्यासत्तित्वेन सन्निकर्षत्वेन हेतुत्वात् तं विना संयुक्तसमवायं विना न तत् रडितत्वप्रत्यक्षं न भवति, रडितत्वप्रकारप्रत्यक्षं न भवति इति न च वाच्यं। तद्विशिष्टज्ञाने विशेषणज्ञानोपक्षीणत्वेन तस्य अहेतुत्वात्। इदानीं विशिष्टज्ञाने विशेषणं यदा भासते तद्विशिष्टज्ञाने रडितत्वविशिष्टज्ञाने रडितत्वे संयुक्तसमवायः आवश्यकः। सत्यरडितस्थले तु इदं रडितमित्याकारकप्रत्यक्षे रडितत्वविशिष्टमेव रडितं भासते। अतः रडितत्वविशिष्टं रडितं यदि भासते तर्हि रडितत्वांशे चक्षुस्संयुक्तसमवायः अपेक्षितः। भ्रमे तु रडितत्वविशिष्टं न भासते, रडितत्वरहितशुक्तिरेव भासते। अतः अत्र संयुक्तसमवायो नापेक्षितः। तद्विशिष्टज्ञाने विशेषज्ञानोपक्षीणत्वेन तस्य अहेतुत्वात्, विशेषणसन्निकर्षस्य भ्रमे अहेतुत्वात्। न हि विशिष्टधीसामग्रीसत्त्वे तेन विना तद्विलम्भः। किञ्च तत्प्रकारकतद्विशेषकज्ञाने प्रकारांशे संयुक्तसमवायः उपक्षीणो भवति। अतः भ्रमात्मकज्ञानं तु तद्विशिष्टविषयकं न भवति इति तत्र संयुक्तसमवायो नापेक्षितः इति। तर्हि कथं वा रडितत्वप्रकारकं शुक्तिविशेषकं प्रत्यक्षं भवितुमर्हति इति चेत् अत्र तु सामग्री अन्या। इदमिति रजतत्वविषयकसन्निकर्ष संस्कारः
अथवा रजतत्वस्मरणम् इदमर्थे इन्द्रियसन्निकर्षः भेदाग्रहः इत्येतत्तृतीयं सामग्री। एतादृशसामग्री सत्त्वे रजतत्वे संयुक्तसमवायः नास्ति इति कृत्वा रजतत्वस्य प्रत्यक्षं न भवति इति वक्तुं न शक्यते। तदेव न हि विशिष्टधीसामग्री सत्त्वे रजतत्वप्रकारकशुक्तिविशेष्यप्रत्यक्षसामग्री सत्त्वे तेन विना संयुक्तसमवायेन विना तद्विलम्बः प्रत्यक्षविलम्बः न भवति। अनन्तरं किञ्च विशेषणज्ञानं विशेष्यसम्बन्धः तयोः असंसर्गाग्रहः इति प्रतिविज्ञा सत्यप्रत्यक्षसाधारणस्य विशिष्टप्रत्यक्षहेतोर्भ्रमेऽपि सम्भवात्। प्रतिविज्ञायां किं कारणमित्युक्ते तत्तारूपविशेषणज्ञानं विशेष्य देवदत्तेन साकम् इन्द्रियसन्निकर्षः चक्षुस्सन्निकर्षः तत्तायाः देवदत्तस्य च असंसर्गाग्रहः एतत् तृतीयं सोऽयं देवदत्तः इत्याकारकविशिष्टप्रत्यक्षं प्रति कारणम्। एवमेव इदं रजतमित्यत्रापि विशेष्ये इदमर्थे चक्षुस्सन्निकर्षः अनन्तरं रजतत्वरूपविशेषणज्ञानं रजतत्वस्य विशेष्यस्य इदमर्थस्य च असंसर्गाग्रहः इति एतत् तृतीयं प्रतिविज्ञायां सत्यप्रत्यक्षे च दृष्टं। सत्यप्रत्यक्षं नाम परमात्मकप्रत्यक्षम्। इदं रजतमित्याकाररजते रजतत्वप्रकारकं यत् प्रत्यक्षं तत्र विशेषणज्ञानं विशेष्येण रजतेन साकं चक्षुस्सन्निकर्षः रजते रजतत्व असंसर्गाग्रहः एतत् तृतीयं सत्यप्रत्यक्षे कारणं। तत्कारणं शुक्तो रजतत्वप्रत्यक्षेपि अस्ति। विशेष्य शुक्त्या साकम् इन्द्रियसन्निकर्षः शुक्तेः रजतत्वस्य च असंसर्ग आग्रहः विशेष्य शुक्तौ चक्षुस्सन्निकर्षस्य वर्तते इति प्रतिविज्ञायां सत्यप्रत्यक्षे च यत् कारणम् इदानीम् उक्तं तृतीयं तत् भ्रमस्थलेपि अस्ति इति विशिष्टप्रत्यक्षं भवितुमर्हत्येव। भ्रमेऽपि सम्भवात्। रजतसाक्षात्कारे रजतसंयोगस्य हेतुत्वेपि विशेष्यसन्निकरणत्वेन हेतुता न तु रजतसंयोगत्वेन। तत्र सत्यप्रत्यक्षे तावत् रजतविशेष्यक रजतत्वप्रकारक प्रत्यक्षं सत्यप्रत्यक्षं भवति। तत्र विशेष्येण रजतेन साकं चक्षुस्सन्निकर्षः दृष्टः। भ्रमे तु शुक्तिविशेष्यकरजतत्वप्रकारक प्रत्यक्षम् अङ्गीक्रियते। अत्र तु विशेष्येण साकं सन्निकर्षो नास्ति किल इति चेत् रजत एवं शङ्का रजतविषयकसाक्षात्कारं प्रति रजतसंयोगः कारणं रजते इन्द्रियसंयोगः कारणं। सत्यरजतस्थले रजतमेव विषयो भवति, रजतत्वेन विषयो भवति। अतः रजतविषयकसाक्षात्कारे रजते चक्षुसंयोगरूपकारणस्य दृष्टत्वात् इदं रजतमिति भ्रमेपि रजतं भासते तादात्म्यसम्बन्धेन। अतः भ्रमोपि रजतविषयकसाक्षात्कारे एव। तत्र चक्षुस्संयोगाभावात् रजतं कथं भासितुमर्हति इति शङ्कायां रजतविषयकसाक्षात्कारे रजतसंयोगः विशेष्यसन्निकर्षत्वेनैव हेतुः, न तु रजतसंयोगत्वेन। सत्यस्थले रजतं विशेष्यो भवति। अतः विशेष्यसन्निकर्षत्वेन रूपेण चक्षुरजतसंयोगस्य कारणत्वमस्ति। रजतसंयोगत्वेन कारणत्वं नास्ति। यदि रजतसंयोगत्वेन कारणत्वं स्यात् तर्हि इदं रजतमिति भ्रमेपि रजतं भासते इति कृत्वा रजतेन साकं संयोगो नास्ति इति रजतविषयकप्रकारकं प्रत्यक्षं वा कथं भवितुमर्हेत् इति शङ्का भवेत्। अतः
सत्यरजतस्थले रजतसंयोगः विशेष्यसन्निकरणत्वेन हेतुः। भ्रमस्थले तु रजतस्य विशेष्यत्वं नास्ति इति कृत्वा रजतसंयोगो नापेक्षितः इति। यत्सामान्ये यत्सामान्यं हेतुः तद्विशेषस्य हेतुत्वात्। एवञ्च तद्विशेषिकप्रत्यक्षे तद्विशेषिकसन्निकर्षो हेतुः वक्तव्यः। इदं तु भ्रमस्तु रजतविशेषिकप्रत्यक्षं न भवति इति रजतसंयोगस्य नापेक्षा। संयोगस्य विशेष्यभानसामग्री अन्तरितत्वेन अन्यथा सिद्धतया विशेषसामग्र्यन्तर अकल्पनात् गौरवाच्च। संयोगस्तावत् विशेष्यभानं प्रत्येव हेतुः। चक्षुस्संयोगः विशेष्यभानं प्रत्येव हेतुः, न तु विशेषणतया भानं प्रत्येव हेतुः। यद्वस्तु विशेष्यतया भासते तत्रैव चक्षुस्सन्निकर्षः आवश्यकः। सत्यरजतस्थले रजतमेव विशेष्यतया भासते, अतः तत्र चक्षुस्संयोगः अस्ति। भ्रमस्थले तु रजतं न विशेष्यतया भासते, प्रकारतया भासते, अतः विशेष्यभानसामग्री संयोगः। प्रकारभानसामग्री तु संयोगो न भवति इति। यदि प्रकारभानं प्रत्यपि संयोगः कारणं तर्हि गौरवं स्यात्। विशेष्यभान एव संयोगस्य सन्निकर्षतया दृष्टत्वात् भवता प्रकारभानेपि संयोगस्य कारणत्वम् अङ्गीक्रियते चेत् गौरवं स्यात्। प्रत्यक्षहेतुत्वेन क्लुप्तविशेषसम्बन्धादेव तदुपपत्तेः। अतः प्रत्यक्षहेतुतया क्लुप्तः यः विशेषसन्निकर्षः तेनैव प्रत्यक्षं भवितुमर्हति। विशेषणेनापि साकं सन्निकर्षः नापेक्षितः इति। अपि च प्रवृत्तौ शुक्तौ रजतत्वविशिष्टसाक्षात्कारोपपत्तेः क्लुप्तविशेष्यसम्बन्धादेव, नाम प्रत्यक्षहेतुत्वेन क्लुप्तः यः विशेष्येण साकं सन्निकर्षः, सः सन्निकर्षः शुक्तौ रजतभ्रमे वर्तते विशेष्यशुक्त्या साकम् इन्द्रियसन्निकर्षस्य सद्भावात्। तद्वशादेव शुक्तो रजतत्वविशिष्टसाक्षात्कारोपपत्तेः रजतत्वेन साकं सन्निकर्षो नापेक्षितः। अपि च प्रवृत्तौ स्वतन्त्रोपस्थित इष्टभेदाग्रह कारणत्वापेक्षया रजतसाक्षात्कारे विशेष्यसन्निकर्षत्वेन हेतुत्वस्य लघुत्वात्। अत्र रजतविषयकसाक्षात्कारं प्रति विशेष्यसन्निकरणत्वेनैव सन्निकरणस्य हेतुत्वं। तेन किं फलति? रजतं यत्र विशेष्यं भवति तत्रैव सन्निकर्षः विशेष्यसन्निकरणत्वेन चक्षुस्संयोगः अपेक्षितः। भ्रमे तु रजतं प्रकारतया भासते, अतः अत्र विशेष्यतया भानाभावात् रजते इन्द्रियसंयोगस्य सन्निकर्षस्य अपेक्षा न भवति इति एतावता उक्तं। यदि तर्हि कथं भ्रमस्थले रजतभानमित्युक्ते स्वातन्त्र्येण रजतस्य उपस्थितिर्वर्तते, उपस्थितिस्मरणम्। अतः स्वतन्त्रतया उपस्थितं यत् रजतं तद्भेद अग्रहादेव इदं रजतमिति भ्रमे उपपन्ने सति रजतविषयकसाक्षात्कारे रजतांशसन्निकर्षः नापेक्षितः। तदेव अपेक्षया रजतसाक्षात्कारे विशेषसन्निकर्षत्वेन हेतुत्वस्य लघुत्वात्। प्राभाकरमते स्वतन्त्रोपस्थित इष्टभेदाग्रहः कारणमिति अङ्गीक्रियते भ्रमम् अस्वीकृत्य। अस्मन्मते तु स्वतन्त्रोपस्थित इष्टभेदाग्रहकारणत्वापेक्षया रजतसाक्षात्कारे विशेषसन्निकर्षत्वेन हेतुत्वम् अङ्गीक्रियते।
अतः सन्निकर्षं विनापि भानं भवितुमर्हति। वस्तुतस्तु दोषात् भ्रमः इति उभयसिद्धं। भ्रमस्तावत् यदा भ्रमो भवति दोषादेव इन्द्रियदोषादेव भ्रमः जायते। भ्रमात्मकं ज्ञानम् एकं ज्ञानं वा भवतु ज्ञानद्वयं वा भवतु दोषस्तु उभाभ्यामपि अङ्गीकृतः। सा दोषात् भ्रमः इति उभयसिद्धं। तत्र भ्रमः न असंसर्गग्रहाभावः, भेदग्रहाभावः भ्रमः इति न वक्तुं शक्यते। किन्तु भ्रमः विशिष्टज्ञानमेव। कुतः असंसर्गग्रहाभावः भ्रमो न भवति इति चेत् असंसर्गग्रहाभावः किं रूपः इति वक्तव्यम्। असंसर्गज्ञानाभावः अधिकरणस्वरूपः इति चेत् ग्रहाभावस्य अधिकरणम् आत्मैव भवति। ग्रहस्य अधिकरणम् आत्मा, अतः ग्रहाभावस्यापि आत्मैव अधिकरणं भवति। यदि असंसर्गग्रहाभावः अधिकरणस्वरूपः तर्हि आत्मस्वरूपः इति फलितं। तस्य तु साध्यत्वमेव न स्यात्, जन्यत्वं न स्यात्। तस्य अधिकरणस्वरूपत्वे असाध्यत्वात् जन्यत्वाभावात् तज्ज्ञानरूपत्वे च असंसर्गग्रहाभावः असंसर्गग्रहाभावविषयकज्ञानरूपः इति यदि अङ्गीक्रियते तर्हि असंसर्गग्रहाभावविषयकज्ञानस्य प्रमात्वात् तत्र दोष एव कारणं न स्यात्। भवता तु दोषजन्यत्वम् अङ्गीकृतं भेदाग्रहे, तदेव उभयतापि बाधा वर्तते भवन्मते। असंसर्गग्रहाभावः अधिकरणस्वरूपश्चेत् तस्य आत्मस्वरूपत्वात् तस्य दोषजन्यत्वं न भवति। असंसर्गग्रहाभावः असंसर्गग्रहाभावविषयकज्ञानरूपश्चेत् तस्य प्रमात्वात् दोषजन्यत्वं नास्ति, गुणजन्यत्वमेव भवेत्। भ्रमस्थानाभिषिक्तप्रमा दोषजन्यैव इति चेत् तदा वदति अन्यत्र प्रमायाः दोषजन्यत्वाभावेपि भ्रमस्थाने स्वीकृता प्रमा दोषजन्या भवति इति चेत् इदानीं भ्रमस्थाने किल असंसर्गग्रहाभावप्रमा स्वीकृता, तस्याः दोषजन्यत्वम् अङ्गीक्रियते इति चेत् न, तस्याः कृतसामग्र्यन्तरजन्यत्वादिति तस्याः नाम प्रमायाः। प्रमा तावत् गुणरूपसामग्र्यन्तरकल्प्ता भवति। एवञ्च प्रमायां गुणोपि कारणम् इति अङ्गीकृतम्। अतः कल्प्ताया गुणरूपा सामग्री तज्जन्यत्वमेव प्रमायाः अस्ति। भ्रमस्थानाभिषिक्तप्रमायाः दोषजन्यत्वाङ्गीकारे क्लुप्तसामग्र्यपेक्षया अन्या सामग्री अङ्गीकरणीया भवति इति गौरवम्। इति भ्रमः असत्यज्ञानमिति। एवञ्च किमासीत् भ्रमः प्रमा न भवति असत्यज्ञानमित्येव स्वीक्रियते। एवं स्वीकृते सति तस्मिन् भ्रमे रटितस्य भानं कथं भवति इति शङ्कायां भवतापि भेदाग्रहं प्रति कारणतया स्वीकृतः दोष एव कारणमिति दोषादेव भ्रमे रटितं भासते। इति अयं मणिकारस्य सिद्धान्तः। पूर्वं तु संस्कारः स्मरणं वा सन्निकर्षः तद्वशात् भ्रमे रटितं भासते इति उक्तम्। इदानीं तु दोषात् भासते इति स्वकीयं सिद्धान्तं निगमयति। यथा प्राभाकरेरपि दोषः कारणमिति अङ्गीकृतं, तस्मादेव रटितं भ्रमे भासते। अपि च असन्निकृष्टमपि रजतं दोषात् भासते इति उपेयम्। अपि च दोषस्य विशिष्टमेव ज्ञानं व्यापारः प्रवृत्तौ तद्धेतत्वस्य कल्प्तत्वात्। इदानीं दोषः प्रवृत्तिं प्रति न साक्षात् कारणं, किन्तु
भ्रमद्वारा एव कामं दोषः भ्रमं जनयित्वा प्रवृत्तिं जनयति एवञ्च मध्ये भ्रमः व्यापारः प्रवृत्तेः दोषस्य च मध्ये भ्रमः व्यापारः सः भ्रमः ज्ञानद्वयरूपः इति भेदाग्रहसहकृत ज्ञानद्वयरूपः इति भवद्भिरुच्यते प्राभाकरैः सः भ्रमः विशिष्टज्ञानमिति अस्माभिरुच्यते अनयोः पक्षयोः कः पक्षः ज्ञायान् इत्युक्ते दोषस्य प्रवृत्तेश्च मध्ये विशिष्टज्ञानं व्यापारः तदभावति तत्प्रकारकज्ञानरूपं ज्ञानमेव तत्र दोषप्रवृत्त्योः मध्ये व्यापारः कुतः इत्युक्ते सत्यस्थले प्रवृत्तिं प्रति हेतुत्वं विशिष्टज्ञानस्य क्लृप्तम् अतः क्लृप्तं यज्ञानं तदेव दोषस्य व्यापारो भवति प्रवृत्तौ तद्धेतुत्वस्य क्लृप्तत्वात् प्रवृत्तिं प्रति विशिष्टज्ञानहेतुत्वस्य क्लृप्तत्वात् न च भेदाग्रहः न व्यापारः कल्पनीयकारणभावत्वात् भेदाग्रहस्य प्रवृत्तिं प्रति कारणत्वं कल्पनीयं भवति विशिष्टज्ञानस्य प्रवृत्तिं प्रति कारणत्वं तु क्लृप्तं सत्यस्थले क्लृप्तम् अतः कारणत्वस्य कल्पनीयत्वात् क्लृप्तं विशिष्टज्ञानमेव दोषाधीनप्रवृत्तावपि व्यापारः इति वक्तव्यम् यत्तु दुष्टात् कार्यं नेति पूर्वमुक्तं विशिष्टज्ञानरूपो भ्रमः दोषविशिष्टात् इन्द्रियात् जायते दोषरहितात् इन्द्रियात् तु परमात्मकज्ञानं जायते इति नैयायिकेन उक्तं तदुपरि प्राभाकरः अवदत् दुष्टात् इन्द्रियात् कथं वा तत्र भ्रमः भवितुमर्हति सर्वत्र दोषः किं करोति इति चेत् दोषयुक्त वस्तुनः यत् कार्यं भवति तत् कार्यं प्रतिबध्नाति दोषः यथा वा कुटजबीजात् अङ्कुरः उत्पद्यते इति मन्यताम् यदि कुटजबीजं मूषकादिदोषदुष्टं भवति मूषकघ्राणादि दोषदुष्टं भवति कुटजबीजात् अङ्कुरं नोत्पद्यते एवञ्च बीजे विद्यमानः दोषः बीजजन्यकार्यमेव प्रतिबध्नाति न तु दुष्टात् बीजात् अन्यत् कार्यं जायते इति लोके दृष्टं तद्वत् इन्द्रिये यदि दोषः भवेत् तर्हि इन्द्रियात् कार्यं न भवति इति वक्तव्यं भ्रमात्मककार्यम् अन्यत् कार्यं भवितुमर्हति कथं भवितुमर्हति सामान्यतः इन्द्रियस्य प्रमाजनकत्वमिति नियमः वर्तते प्रमाजनकस्य इन्द्रियस्य दुष्टत्वे भ्रमजनकत्वं भवति इति कथं वक्तुं शक्यते यथा वा अङ्कुरविशेषजनकस्य कुटजबीजस्य दुष्टत्वे तस्मात् अङ्कुरविशेषः न जायेत तावता यवाङ्कुरः विजातीयः यवाङ्कुरः जायेत वा तद्वत् प्रमाजनकत्वेन क्लुप्तस्य इन्द्रियस्य दुष्टत्वे प्रमाणः स्यात् भ्रमः कथं भवितुमर्हति इति पूर्वमुक्तं प्राभाकरेण तत्र इदानीम् अयं नैयायिकः समाधत्ते यत्तु दुष्टात् कार्यं नेति तत्र बीजेन्द्रियसाधारणं न दुष्टत्वमेकमस्ति दृष्टान्ते बीजे विद्यमानः दोषः अन्यः इन्द्रिये विद्यमानः दोषः अन्यः बीजे विद्यमानस्य दोषस्य अयं स्वभावः यत् बीजजन्य अङ्कुरस्य उत्पत्तौ प्रतिबन्धः इति यवाङ्कुरजनकत्वं नास्ति इति तत्र भवतु इन्द्रिये विद्यमानस्य दोषस्य तु अयं स्वभावः यत् इन्द्रियं यादृशज्ञानजननस्वभावम् आसीत् तज्ज्ञानविलक्षणज्ञानजनकत्वम् इन्द्रिये विद्यमानस्य दोषस्य इति अङ्गीकुर्मः अतः दोषाणां वैचित्र्यात् एकरूपेणैव दोषेण भवितव्यमिति नास्ति निर्बन्धः इति तत्र बीजेन्द्रियसाधारणं न दुष्टत्वमेकमस्ति अतः विचित्राः दोषाः भवन्ति केचन दोषाः कार्यं प्रतिबध्नन्ति
केचन दोषाः कार्यान्तरं विलक्षणकार्यं जनयितुं शक्नुवन्ति। एवञ्च किमागतमेतावता दोषात् भ्रमात्मकज्ञानं जायते, विशिष्टज्ञानं जायते, ततः प्रवृत्तिर्जायते इति। इतः परम् एवं प्रत्यक्षमपि अन्यथा ख्यातो मानं कारणबाधाभावात् अन्यथा ख्यातौ अनुमानप्रमाणं पूर्वमुपन्यस्तं तादृश अनुमानप्रमाणे विद्यमानाः दोषाश्च परिहृताः। इदानीं प्रत्यक्षमपि अन्यथा ख्यातो प्रमाणमिति वदति। अन्यस्य अन्यथाभानं प्रति प्रत्यक्षमपि कारणं। कारणबाधाभावात् कारणस्य बाधाभावात् कारणसद्भावादिति यावत् बाधकप्रमाणाभावात् प्रत्यक्षमपि अन्यथा ख्यातो प्रमाणम्। इदं रचितमिति विशिष्टप्रत्यक्षं जायते किल, इदं प्रत्यक्षम् अन्यथा ख्यातो प्रमाणमिति वदामः। अपि च अनुव्यवसायरूपं प्रत्यक्षम् अन्यस्य अन्यथाभाने प्रमाणं भवति। तथा हि इदं रजततया जानामि इति अनुव्यवसायसाक्षिकमेव अन्यस्य अन्यथाभानम्। शुक्तौ इदं रजतमिति ज्ञानं जातं, तदनन्तरं तस्य अनुव्यवसायो भवति इदं रजततया जानामि, अहम् इदं रजततया जानामि इति। तस्य अर्थः अहम् इदमर्थविशेषिक रजतत्वप्रकारकज्ञानवान् इत्यर्थः। अत्र ज्ञानविषयकं ज्ञानम् अनुव्यवसायः। अतः व्यवसायः यदि इदमर्थविशेषिकरजतत्वप्रकारको न स्यात् तर्हि अनुव्यवसायः इदमर्थविशेषिकरजतत्वप्रकारकत्वेन ज्ञानं कथं विषयीकुर्यात्। यतः इदं रजततया जानामि इति अनुव्यवसायः इदमर्थविशेषिकरजतत्वप्रकारकत्वेन ज्ञानं विषयीकरोति, अतः व्यवसायरूपं ज्ञानं विषयीकरोति। अतः व्यवसायरूपं ज्ञानम् इदमर्थविशेषिकरजतत्वप्रकारकम् इति सिद्ध्यति। तेन अन्यस्य अन्यथाभानम् आगतम्। अन्यस्य इदमर्थस्य शुक्तेः रजततया भानम् अनेन अनुव्यवसायेन सिद्ध्यति इति। न हि विषयत्वे अनुव्यवसायात् अन्यत् प्रमाणम्। सविषयकत्वे ज्ञानस्य सविषयकत्वे अनुव्यवसायः एव प्रमाणम्। अस्मिन् ज्ञाने अयं विषयः इति कथं निर्णीयते? अनुव्यवसायादेव। एतद्विषयकज्ञानमानहम् इत्याकारक अनुव्यवसायादेव व्यवसाये अयं विषयः इति निर्णीयते। इदानीं न हि अतद्विषयः तज्ज्ञानविषयत्वेन न वा तदविषयकं तद्विषयकत्वेन अनुव्यवसीयते। इदानीं व्यवसाये यः विषयः न भवति सः व्यवसायविषयत्वेन अनुव्यवसायेन न गृह्येत। अनुव्यवसायः सविषयकं व्यवसायं विषयीकरोति। एवञ्च सविषयकं व्यवसायं यदा विषयीकरोति तदानीं सः विषयः व्यवसायेपि विषयो भवेत्। व्यवसाये यः न विषयः सः व्यवसायविषयत्वेन अनुव्यवसायेन न गृह्येत। तदेव उक्तं। न हि अतद्विषयः तस्मिन् ज्ञाने यः न विषयः व्यवसायात्मकज्ञाने यः न विषयः सः तज्ज्ञानविषयत्वेन व्यवसायरूपज्ञानविषयत्वेन अनुव्यवसीयते, अनुव्यवसायेन न गृह्यते। न वा तद्विषयकं तद्विषयकत्वेन अनुव्यवसीयते। घटाविषयकं ज्ञानं घटविषयकत्वेन न अनुव्यवसीयेत। यदि घटाविषयकं ज्ञानं घटविषयकत्वेन अनुव्यवसीयेत तर्हि घटाविषयकत्वाभाववति ज्ञाने घटाविषयकत्व
यदि घटाविषयकं ज्ञानं घटविषयकत्वेन अनुव्यवसीयेत तर्हि घटविषयकत्वाभाववति ज्ञाने घटविषयकत्वप्रकारकतया अनुव्यवसायस्य भ्रमत्वं भवेत्। अनुव्यवसायः प्रमा इति सर्वैः अङ्गीक्रियते, तदेव अनुव्यवसायस्य प्रमात्वनियमात्। अन्यथा घटज्ञानेपि कदाचित् पटं जानामि इति स्यात्। अन्यविषयकं व्यवसायम् अन्यविषयकतया यदि अनुव्यवसायः विषयीकुर्यात् तर्हि घटविषयकं ज्ञानं पटविषयकतया अनुव्यवसायः विषयीकुर्यात्। तथा च यस्य अयं घटः इति ज्ञानं वर्तते तस्य तादृशज्ञानानन्तरम् अहं पटं जानामि इति अनुव्यवसायो भवेत्। तथा न भवति। तथा च इदं रटिततया जानामि इति अनुव्यवसायबलात् जानामि इत्यनेन विषयीक्रियमाणः व्यवसायः इदमर्थविशेषिकरटितत्वप्रकारकः इति सिद्ध्यति। तथा च तदभावति तद्विशेषिकभ्रमः एतादृश अनुव्यवसायेन सिद्ध्यति इति आगतम्। न च भेदाग्रहदशायां रटितज्ञानविषयत्व असंसर्ग आग्रहः तदा वदति यदा तावत् भ्रमस्थले सत्यस्थले तु भेदाग्रहो नास्ति। भ्रमस्थले तु इदमर्थे रटितभेद आग्रहः वर्तते। एवञ्च रटितभेद आग्रहदशायाम् इदं रटिततया जानामि इति अनुव्यवसायो जायते। स च अनुव्यवसायः इदं रटितमित्याकारकव्यवसायं न विषयीकरोति, किन्तु अनुव्यवसायस्य स्वरूपमेव। अनुव्यवसायो नाम इदं शुक्तिविशेषक रटितत्वप्रकारक ज्ञानविषयकः अनुव्यवसायः न, किन्तु अनुव्यवसायो नाम रटितज्ञानविषयत्व असंसर्गाग्रहः एव अनुव्यवसायः। इदानीं रटितप्रकारक ज्ञानविषयत्वं तावत् शुक्तो वर्तते। अतः ज्ञानविषयत्व रटितत्वप्रकारकज्ञानविषयत्वं शुक्तौ वस्तुतः नास्ति। अतः ज्ञानविषयत्व असंसर्ग एव वर्तते। तादृश असंसर्गं न गृह्णाति अनुव्यवसायः। एवञ्च अनुव्यवसायः रटितज्ञानविषयत्व असंसर्ग आग्रह एव भवति। भेदाग्रहदशायाम् एवं भवति इति तदा वदति। तथा वक्तुं न शक्यते। भेदाग्रहदशायाम् अयम् अनुव्यवसायः रटितज्ञानविषयत्व असंसर्गाग्रहरूपः इति यद्युच्यते, तर्हि भेदग्रहेपि शुक्तौ रटितभेदग्रहेपि शुक्तिः रटितत्वेन मया ज्ञाता। सुक्तौ रटितज्ञानं मे वृत्तम् इति अनुव्यवसायो जायते। अतः एतादृश अनुव्यवसायः कथं भवेत्? भेद अग्रहदशायां किल तथा उक्तं भवति। भेदग्रहकालेपि एवम् अनुव्यवसायो अस्ति इति कृत्वा अनुव्यवसायः रटितज्ञानविषयत्व असंसर्गाग्रहः इति वक्तुं न शक्यते। रटितत्वप्रकारक ज्ञानविषयत्वस्य यः असंसर्गः अभावः तद्ग्रहाभावः इति वक्तुं न शक्यते इति। अथ विचारसाध्य असंसर्गग्रहबाध्यः अयम् असंसर्गाग्रहः तेन विचारं विना भेदग्रहेपि अवतिष्ठते इति चेत् अत्र शङ्कते। भेदग्रहे सतीति किमर्थम् उक्तम् इत्युक्ते तदा विचारः अत्र विचारशब्दस्य शुक्तिः न रटितत्वप्रकारकधीविशेष्यः। नैयायिकाः शुक्तिः रटितत्वप्रकारकधीविशेष्यः इति अङ्गीकरोति। भावाग्रहः वदति शुक्तिः न रटितत्वप्रकारकधीविशेष्यः रजतभिन्नत्वात् घटादिवत्।
यथा रटितभिन्नः घटादिः रटितत्वप्रकारकधीविशेष्यो न भवति तथा शुक्तिरपि रटितत्वप्रकारकधीविशेष्यो न भवति इति अनुमानमेव विचारः। तादृशविचारेण साध्यः विचारजन्यः यः असंसर्गग्रहः शुक्तौ रटितत्वप्रकारकत्वावच्छिन्न ज्ञानविशेष्यत्व असंसर्गग्रहः। शुक्तौ तावत् रटितत्वप्रकारकज्ञानविशेष्यत्वं नास्ति प्राभाकरमते, अतः ज्ञानविशेष्यत्व असंसर्गः शुक्तौ वर्तते। तादृश असंसर्ग अग्रहः एतादृशविचारसाध्यः रटितत्वप्रकारकधीविशेष्यः न भवति इत्याकारक अनुमानेन असंसर्गग्रहः शुक्तो रटितत्वप्रकारकत्वावच्छिन्न ज्ञानविशेष्यत्व असंसर्गग्रहः जायते, ज्ञानविशेषत्वं नास्ति इति ज्ञायते। एतादृश अनुमानेन तादृश असंसर्गग्रहेण बाध्यः नाम असंसर्गग्रहाभावः ग्रहाभावरूपः यः असंसर्गाग्रहः नाम शुक्तौ निरुक्तविशेषत्व असंसर्ग अग्रहः इति यावत् स एव अयम् अनुव्यवसायः। शुक्तिः रटितत्वेन मया ज्ञाता, शुक्तो रटितज्ञानं मे वृत्तम् इत्याकारक अनुव्यवसायः किं रूपः इति चेत् शुक्तिः न रटितत्वप्रकारकधीविशेष्यः रटितभिन्नत्वात् इत्याकारक अनुमानरूपः यः विचारः तादृशविचारजन्यः यः असंसर्गग्रहः शुक्तो रटितत्वप्रकारकत्वावच्छिन्न ज्ञानविशेष्यत्व असंसर्गग्रहः तदभावरूपः यः असंसर्गाग्रहः शुक्तौ रटितत्वनिष्ठप्रकारतानिरूपित ज्ञानविशेष्यत्व असंसर्गग्रहः स एव अनुव्यवसायः इति। एवञ्च अनेन अनुव्यवसायेन शुक्तिविशेषरटितत्वप्रकारकत्वं ज्ञानस्य न सिद्ध्यति इति शङ्का। इति चेत् न विचारसाध्यो असंसर्गः तेन विचारं विना भेदग्रहेऽपि अवतिष्ठते। तादृशविचारसाध्य असंसर्गग्रहं विनापि शुक्तिरटितयोः भेदग्रहेऽपि अयम् अनुव्यवसायः अवतिष्ठते इति चेन्न इदं रटिततया जानामि इत्यत्र शुक्तिकर्मकरटितत्वप्रकारकज्ञान असंसर्गाग्रहस्य आत्मन्यसम्भवात् तादृशज्ञान अप्रसिद्धेः। यदा तावत् अयम् इदं रटिततया जानामि इति व्यवहरति तदानीं शुक्तिविशेषकरटितत्वप्रकारक ज्ञानं तस्य वर्तते, अतः ज्ञान असंसर्ग अग्रहः वक्तुं न शक्यते। ज्ञान असंसर्ग अग्रहस्य आत्मन्यसम्भवात् कुतः इत्युक्ते तस्यां दशायां शुक्तिकर्मकरटितत्वप्रकारकज्ञानमेव आत्मनि वर्तते, तथा ज्ञान असंसर्गो नास्ति। असंसर्गो नास्ति इति कृत्वा असंसर्गग्रहोऽपि असंसर्ग अग्रहरूप ज्ञानमपि न भवितुमर्हति। तादृशज्ञानप्रसिद्धेः कुतः भवन्मते शुक्तिविशेषकरटितत्वप्रकारकज्ञान असंसर्ग अग्रहे एव आत्मनिष्ठः हेतुः वाच्यः स च न सम्भवति। तादृशज्ञान अप्रसिद्धेः शुक्तिविशेषकरटितत्वप्रकारकज्ञानस्यैव अप्रसिद्ध्या तादृशज्ञान असंसर्गोऽपि अप्रसिद्धः असंसर्ग अग्रहोऽपि अप्रसिद्धः, अतः आत्मन्यसम्भवात् शुक्तिकर्मकरटितत्वप्रकारकज्ञान असंसर्ग अग्रहः अनुव्यवसायः इति पूर्वं भवद्भिरुक्तं किल। तत्र शुक्तिकर्मकरटितत्वप्रकारकज्ञानस्यैव अप्रसिद्ध्या तद्घटितः असंसर्गाग्रहः अनुव्यवसायः इति वक्तुं न शक्यते। न च इदं जानामि रटितं जानामि इति तदाकारः तदुपरि वदति
ఇదం రడితం ఇత్యాకారక జ్ఞానానంతరం ఇదం రడితతయా జానామి ఇది నా అనువ్యవసాయः కింటు ఇదం జానామి రడితం జానామి ఇత్యేవ అనువ్యవసాయస్య ఆకారः తేన ఇదం ఇత్యేకార ఏకం జ్ఞానం రడితమితి ఏకం జ్ఞానమితి జ్ఞానద్వయమేవ సిద్ధ్యతే ఇదం విశేషిక రడితత్వప్రకారక జ్ఞానరూప వ్యవసాయः అనేన అనువ్యవసాయేన న సిద్ధ్యతి అతः మమ మతే ఇదం జానామి రడితం జానామి ఇత్యేవ అనువ్యవసాయస్య ఆకారः ఇది శంక తత్ర వదతి తృతీయార్థస్య ప్రకారత్వేన ప్రకారిణः అభానే అభానప్రసంగాత్ ఇదం రజతతయా జానామి ఇत्यपि अनुभवो वर्तते अत्र रजततया इति तृतीयायाः प्रकारत्वम् अर्थः भवति अतः रजतत्वनिष्ठ प्रकारताकज्ञानमेव अनुव्यवसाये विषयो भवति रजतत्वनिष्ठ प्रकारताकज्ञानमित्युक्ते प्रकारिणः विशेषस्य अभाने कथं वा प्रकारत्वेन भानं भवितुमर्हति अतः प्रकारिणः अभाने अभानप्रसङ्गात् विशिष्टज्ञानं च सर्वत्र विशेषणविशेष्यं विशिष्टज्ञानं सर्वमपि विशेषणं विशेष्यं उभयसम्बन्धी इत्यर्थः इति अन्यथाभानमपि तथा अन्यथाभानमपि विशेषणविशेष्य उभयविषयकं भवति विशेषणविषयकं ज्ञानमन्यते विशेष्यविषयकं ज्ञानमन्यते इति वक्तुं न शक्यते सत्यस्थले विशिष्टज्ञानं सर्वं विशेषणविशेष्य उभयविषयमिति प्रसिद्धम् अतः भ्रमोऽपि विशेषणविशेष्य उभयविषयकः एव न तु विशेषणविषयकं ज्ञानमन्यते विशेष्यविषयकं ज्ञानमन्यते इति वक्तुं न शक्यते ज्ञानद्वयं वक्तुं न शक्यते तर्हि ज्ञाने रडितत्व अनभ्युपगमात् विशेषणविशेष्यविषयकत्वात् न साकारवादः तत्र साकारवादः बौद्धानां भवति विषयं विनैव तदाकारं ज्ञानं जायते इति साकारवादः पूर्वमुक्तः इदानीं ज्ञाने रडितत्वम् इति आकारः यदि स्यात् तर्हि साकारवादः भवितुमर्हति ज्ञाने तु रडितत्वं नास्ति रडितत्वं तु रजतगतं ज्ञाने नास्ति किञ्च ज्ञानं तावत् विशेषणविशेष्य उभयविषयकं भवति इति कृत्वा केवलं विशेषणमात्रं ज्ञाने आकारः इति वक्तुं न शक्यते नाम तद् अनभ्युपगमात् चेत्यर्थः विशेषणविशेष्य विषयकमेव ज्ञानं भवति न तु विशेषणविशेष्य आश्रयः ज्ञानम् आकार आश्रयः ज्ञानं न भवति किन्तु आकारविषयकं भवति अस्य अयमभिप्रायः ज्ञाने रडितत्वरूप आकार अनभ्युपगमात् विशेषणविशेष्यरूप आकारविषयकत्वात् विशेषणविशेष्य आकारद्वयं तत्र नास्ति इति साकारवादोऽपि न युक्तः इति तदनन्तरं यत्तु ज्ञानमिथ्यात्वे बाध्यबाधकव्यवस्था न स्यात् अविशेषात् इति प्राभाकरेण उक्तं सर्वमपि ज्ञानं यथार्थमिति वक्तव्यं यदि किञ्चित् ज्ञानं मिथ्या भवेत् अयथार्थं भवेत् तर्हि इदं ज्ञानं बाध्यम् इदं ज्ञानं बाधकम् इति ज्ञानयोः बाध्यबाधकव्यवस्था न स्यात् सर्वस्यापि ज्ञानस्य सत्यत्वात् किं ज्ञानं केन ज्ञानेन बाध्येत यदि मिथ्या भवेत् तर्हि मिथ्याभूतज्ञानं सत्यज्ञानेन बाध्यते इति वक्तुं शक्यते सर्वं ज्ञानं सत्यं चेत् बाध्यबाधकव्यवस्था कथं भवेत् इति यदुक्तं तस्य समाधानं कथयति अनन्यतासिद्धायाः धियः बाधकत्वात् अस्माकं मते कानिचित् ज्ञानानि असत्यानि भ्रमरूपाणि कानिचित् ज्ञानानि सत्यानि भवन्ति बाध्यबाधकव्यवस्था कथमिति चेत् सत्या वा भवतु असत्या वा भवतु अनन्यतासिद्धा बुद्धिः बाधिका अन्यथासिद्धा बुद्धिः बाध्या इति व्यवस्था अस्माभिः स्वीक्रियते किम् अनन्यतासिद्धं किम् अन्यथासिद्धं
बाध्यबाधकभावः कुत्र भवति इति शङ्कायां तत्र उदाहरणं प्रदर्शयति। तथा हि यत्र दुष्टादुष्ट इन्द्रियजन्यं परस्परनिरपेक्षम् एकत्र विरुद्धज्ञानद्वयम् उत्पद्यते। एकस्मिन्नेव वस्तुनि दुष्टेन्द्रियवशात् यथा पुरोवर्तिनि वस्तुनि दुष्टेन्द्रियवशात् कस्यचित् पुरोवर्तिशुक्तौ इदं रडितमिति ज्ञानं जायते। कस्यचित् अदुष्टेन्द्रियवशात् रडते रडितमिति ज्ञानं जायते। अतः यत्र दुष्ट अदुष्ट इन्द्रियजन्यं परस्परनिरपेक्षम् एकत्र विरुद्धं ज्ञानद्वयम् उत्पद्यते। अयमाशयः पुरतः शुक्तिर्वर्तते इति मन्यताम्। शुक्तिर्वर्तते, शुक्तौ कस्यचित् पुरुषस्य रजतमिति ज्ञानं जायते, कस्यचित् पुरुषस्य शुक्तिः इत्येव ज्ञानं जायते। तत्र शुक्तौ रजतज्ञानं प्रति दुष्टेन्द्रियं कारणं, शुक्तौ शुक्तित्वज्ञानं प्रति अदुष्टेन्द्रियं कारणम्। एवञ्च परस्परविरुद्धम् इयं शुक्तिः इदं रजतमित्याकारं ज्ञानद्वयं जायते। तत्र प्रथमम् अनुपजातविरोधित्वात् न अनागतं बाधते तस्य अप्राप्तत्वात् ज्ञानद्वयम् उत्पद्यते, विरुद्धं ज्ञानद्वयम् उत्पद्यते इति मन्यताम्। तदपि ज्ञानद्वयम् एकस्यैव पुरुषस्य वा द्वयोः पुरुषयोर्वा इति विचारे यदि एकस्यैव पुरुषस्य जायते इति मन्यताम्। दोषदशायां शुक्तो रजतमिति ज्ञानं जायते, इन्द्रियदोषाभावे शुक्तौ शुक्तिः इति ज्ञानं जायते। तत्र प्राथमिकं यद् ज्ञानमस्ति तत्र प्रथमं ज्ञानमेव बाधकं। प्रथमम् अनुपजातविरोधित्वात् न अनागतं बाधते तस्य अप्राप्तत्वात्। यत्र विरुद्धं ज्ञानद्वयम् उत्पद्यते तत्र प्राथमिकं यद् ज्ञानं वर्तते तत् भविष्यज्ञानं न बाधते। कुतः? भविष्यज्ञानस्य प्राथमिकज्ञान उत्पत्तिकाले अभावात्, अनुत्पन्नत्वात्। तत्र प्रथमम् अनुपजातविरोधित्वात्, अनुपजातं विरोधि यस्य तत्, द्वितीयस्य विरुद्धज्ञानस्य अजातत्वात् अजातम् अनागतं ज्ञानं नैव बाधते प्राथमिकं ज्ञानं। पूर्वज्ञानविरुद्धं यद् उत्तरं ज्ञानं तत् स्वकारणात् उत्पद्यमानं दोषाद्वा अदोषाद्वा उत्पद्यमानम् उपजातविरोधितया पूर्वं प्राथमिकम् उत्तरज्ञानविरुद्धं यज्ञानं तज्जातमस्ति। अतः तद्बाधं विना स्वयं न उदेतुमर्हति इति कृत्वा उत्तरं ज्ञानं पूर्वज्ञानविरुद्धं पूर्वज्ञानबाधात्मकमेव उत्पद्यते, अन्यथा नोत्पद्येते एव। पूर्वज्ञानं यदि न बाधते तर्हि उत्तरं ज्ञानं नैव उत्पद्येते एव। न च एवमेवेति वाच्यम्, उत्तरं ज्ञानं नोत्पद्यते इत्येव उच्यताम् इति चेत् न, अनुभवविरोधः। एवञ्च प्रथमतः एकं ज्ञानं जातं दोषवशात्, अनन्तरं तु एकं ज्ञानं जायते, तद्विरुद्धमेकं ज्ञानं जायते। तद्विरुद्धं ज्ञानं नैवोत्पद्यते इति वक्तुं न शक्यते। अनुभवः विरुद्धस्य उत्तरज्ञानस्य जायमानतया अनुभवः अस्ति, अनुभवविरोधात्। एतावता किमागतमिति चेत् बाध्यबाधकभावव्यवस्था कथमिति चेत् विरुद्धयोर्ज्ञानयोरेव बाध्यबाधकभावः। विरुद्धयोर्ज्ञानयोर्मध्ये पूर्वज्ञानम् उत्तरज्ञानस्य बाधकं न भवति, उत्तरज्ञानं तु पूर्वज्ञानस्य बाधकं भवति। पूर्वज्ञानकाले स्वविरोधिना उत्तरज्ञानस्य अजातत्वात् तस्य बाधकं न भवति। उत्तरज्ञानं तु स्वकाले स्वविरोधिना पूर्वज्ञानस्य उत्पन्नत्वात् तद् बाधकं भवति इति व्यवस्था। इदमेव उक्तं भट्टपादैः। पूर्वात् परबलीयस्त्वं तत्र नाम प्रतीयते, अन्योन्यनिरपेक्षाणां यत्र जन्म धियां भवेत्। परस्पर अपेक्षां विनैव परस्परविरुद्धं ज्ञानद्वयं यत्र भवति तत्र पूर्वज्ञानापेक्षया उत्तरज्ञानस्य बलीयस्त्वम्, उत्तरं ज्ञानं पूर्वज्ञानं बाधते इति।
यत्र पूर्वापेक्षम् उत्तरं ज्ञानम् उत्पत्तुम् उन्मुखं तत्र उपजीव्य पूर्वविरोधेन उत्तरं नोत्पद्यते अतः अजातं सत्पूर्वं कथं बाधताम्। एवञ्च अन्योन्यनिरपेक्षाणामिति उक्तम्। उत्तरं ज्ञानं यदि पूर्वज्ञानसापेक्षं भवेत् तर्हि उपजीव्यविरोधात् उपजीव्यं पूर्वज्ञानं बाधितं न शक्नोति। यदि पूर्वज्ञाननिरपेक्षम् उत्तरं ज्ञानं जायते तदानीमेव पूर्वज्ञानस्य उत्तरज्ञानं बाधकम्। पूर्वज्ञानम् उपजीव्य उत्तरज्ञानं जायते चेत् उत्तरज्ञानमेव बाध्यते पूर्वज्ञानेन। कुतः उपजीव्यबाध अयोगात्। तदेव यत्र पूर्वापेक्षम् उत्तरं ज्ञानम् उत्पत्तुम् उन्मुखं तत्र उपजीव्यपूर्वज्ञानविरोधेन उत्तरं नोत्पद्यते अतः अजातं सत् पूर्वं कथं बाधताम्। एवञ्च उत्तरज्ञानमेव यदि नोत्पन्नं तर्हि अजातम् उत्तरज्ञानं कथं पूर्वज्ञानं बाधेत। अत्र अजातं सत् इति प्रथमाविभक्त्यन्तं, पूर्वम् इत्येतत् द्वितीयाविभक्त्यन्तम्। एवञ्च पूर्वसापेक्षं यदि उत्तरं ज्ञानं तर्हि उपजीव्यविरोधात् उत्तरज्ञानं नैव उत्पद्यते अतः अनुत्पन्नम् उत्तरं ज्ञानं पूर्वज्ञानबाधकं कथं भवेत्। अतः परस्परनिरपेक्षतया द्वयोः विरुद्धज्ञानयोः उत्पत्तौ पूर्वस्य परं बाधकमिति व्यवस्था। यथा प्रत्यक्षादिविरुद्धानुमितिः, प्रत्यक्षविरुद्ध अनुमितिः प्रत्यक्षं न बाधते। कुतः? प्रत्यक्षस्य अनुमित्युपजीव्यत्वात् तद्वत् प्रकृतेः। अस्तु न बाध्यबाधकभावव्यवस्था कथं भवति इति शङ्कायाः इदानीं व्यवस्था एवं रूपेण भवति इति उपपादनं कृतं। तदनन्तरं काचन शङ्का, ननु भ्रमस्य किं बाध्यते? इदानीं भ्रमात्मकज्ञानमस्ति इति मन्यताम्। भ्रमात्मकज्ञानं केन बाध्यते? परमात्मकज्ञानेन बाध्यते। भ्रमात्मकज्ञानविरुद्धेन परमात्मकज्ञानेन भ्रमात्मकज्ञानं बाध्यते इति वक्तव्यं। यथा वा शुक्तौ इदं रटितमित्याकारकं भ्रमात्मकज्ञानम् उत्पन्नं, तदनन्तरं नेदं रटितम् अपि तु शुक्तिः इति परमात्मकज्ञानं जायते। तेन परमात्मकज्ञानेन भ्रमः बाध्यते इति वक्तव्यं। तत्र किं भ्रमस्वरूपं बाध्यते वा? भ्रमस्य किं बाध्यते नाम भ्रमस्य स्वरूपं बाध्यते वा? भ्रमे यत् रटितत्वप्रकारकत्वमस्ति तद् बाध्यते वा? यत् शुक्तिविषयकत्वमस्ति तद् बाध्यते वा इति शङ्का। भ्रमज्ञानस्वरूपं न बाधितुं शक्यते। ज्ञानस्वरूपं तु वर्तते एव, भ्रमात्मकज्ञानं जातमेव। अतः स्वरूपस्य सद्भावात् भ्रमात्मकज्ञानस्वरूपस्य बाधः न भवितुमर्हति। भ्रमे रटितत्वप्रकारकत्वं शुक्तिविषयकत्वं वा न बाधितुं शक्यते। वस्तुतः रटितप्रकारकत्वमपि अस्ति, शुक्तिविषयकत्वमपि अस्ति। विद्यमानस्य तस्य अपनयः कथं भवितुमर्हति? तयोः अपनयितुम् अशक्यत्वात् जातं हि तत् रटितत्वेन शुक्तिं विषयीकृत्य भ्रमात्मकज्ञानं हि रटितत्वेन रूपेण शुक्तिं विषयीकृत्य जातम्। अतः शुक्तिविषयकत्वं रटितत्वप्रकारकत्वं च तत्र वर्तते एव, तस्य बाधः कथं भवितुमर्हति? नापि व्यवहारः प्रवृत्तिः। भ्रमात्मकज्ञानात् या प्रवृत्तिर्जायते सा प्रवृत्तिः प्रमया बाध्यते इति चेत् प्रवृत्तिरपि जाता एव वर्तते। भ्रमात् कश्चित् प्रवर्तते एव, अतः प्रवृत्तेरपि जातत्वात् नापि व्यवहारः नापि प्रवृत्तिः बाध्यते प्रवृत्तेः वृत्तत्वात्। नापि अनागतव्यवहारजनकत्वं भविष्यत्प्रवृत्तिजनकत्वं बाधः इत्युच्यते इति चेत् तस्य कारणाभावादेव असम्भवात् नापि अनागतव्यवहार अजनकत्वम् इति स्यात् इति मन्ये।
अतः भविष्यत् प्रवृत्ति विघटकत्वं प्रमया क्रियते इति चेत् भ्रमवशात् यः अनागतः व्यवहारः तद्बाधः प्रमया क्रियते इति चेत् तादृश भविष्यत् प्रवृत्तेः कारणाभावादेव असम्भवात्। इदानीं भ्रमो अस्ति, भविष्यत्कालिकी या प्रवृत्तिः तदानीं प्रवृत्तेः कारणं यदि स्यात् तर्हि भविष्यति, कारणाभावादेव असम्भवात् इति शङ्का उच्यते। बाधकेन भ्रमस्य भ्रमत्वबुद्धिरेव बाधः। आदौ इदं रटितमिति भ्रमो जातः, तदनन्तरं रटितत्वप्रमा जायते, शुक्तित्वप्रमा जायते। शुक्तित्वप्रमया भ्रमस्य भ्रमत्वबुद्धिः पूर्वं मम उत्पन्नं यत् ज्ञानं सः भ्रमः। ज्ञानोत्पत्तिकाले इदं ज्ञानं भ्रमः इति न मन्यते, किन्तु बाधकज्ञानोत्पत्तिकाले एव पूर्वम् उत्पन्नं ज्ञानं भ्रमः इति मन्यते। तथा च बाधकज्ञानेन भ्रमस्य स्वरूपं वा सविषयकत्वं वा न बाध्यते, किन्तु बाधकज्ञानेन भ्रमस्य भ्रमत्वबुद्धिर्भवति। इदं ज्ञानं भ्रमः इति बुद्धिर्जायते, तथा भ्रमत्वबुद्धिरेव बाधः इति उच्यते। यत्तु धियाम् अयथार्थत्वे कथम् आश्वासः इति। इदानीं एतावता किमागतं, कानिचन ज्ञानानि यथार्थानि, कानिचन ज्ञानानि अयथार्थानि इति भ्रमप्रमरूपेण ज्ञानद्वयम् अवश्यम् अङ्गीकरणीयम्। उभयोपि ज्ञानं विशिष्टज्ञानात्मकमेव इति उक्तं। तत्र पराभाकरैः कश्चन दोषः उद्भावितः। यदि ज्ञानम् अयथार्थं भवेत्, यत्किमपि ज्ञानं यदि अयथार्थं भवेत् तर्हि यथार्थज्ञानेपि तादृशज्ञानवत् अयथार्थं वा इति अविश्वासो भवेत्। अतः क्वचित् ज्ञाने विश्वासः भवति किल, सः विश्वासः ज्ञानस्य यथार्थत्वे सत्येव विश्वासो भवितुमर्हति। धियाम् अयथार्थत्वे तु अयथार्थधीदृष्टान्तेन यथार्थ बुद्धावपि अनाश्वासः भवेत्। अनाश्वासो नाम अप्रामाण्यबुद्धिर्भवेत्। अतः यथार्थत्वाभावे प्रामाण्यज्ञानरूपः आश्वासः विश्वासः कथं स्यात् इति उक्तं। तन्न प्रामाण्यग्रहोपायस्य दर्शितत्वात्। इदानीम् आश्वासो नाम प्रामाण्यग्रह एव किल आश्वासः। इदं ज्ञानं प्रमा इत्याकारक आश्वासं प्रति उपायाः पूर्वं प्रदर्शिताः। तादृश उपायेन प्रामाण्यज्ञानरूप आश्वासः भवितुमर्हति। सत्यत्वनियमेपि सतसंसर्गाग्रहस्य अगृहीतासंसर्गस्य ज्ञानद्वयस्य च बहुश्रुदर्शनात् कथम् आश्वासः। एवञ्च भवन्मतेपि असंसर्गाग्रहः वस्तुतः वर्तते। विद्यमानस्य असंसर्गस्य अग्रहः कुतिर्भवति, अविद्यमानस्यापि असंसर्गस्य विद्यमानस्य असंसर्गस्य अग्रहोऽपि क्वचित् भवितुमर्हति। एवञ्च सदसंसर्ग अग्रहस्य अगृहीत असंसर्गस्य ज्ञानद्वयस्य च सदसंसर्गाग्रहः अगृहीत असंसर्गज्ञानद्वयम् इति बहुत्र दृश्यते। इदानीम् एकस्मिन् ज्ञाने सति इदं किम् अगृहीतासंसर्गज्ञानद्वयम् उत सदसंसर्गाग्रहः इति सन्देहात् विश्वासः भवितुमर्हति भवन्मतेपि। ज्ञानद्वयस्य च बहुर्दर्शनात् कथमाश्वासः इति। अथ सदसंसर्गाग्रहस्य प्रतिसन्धानं विलम्बितं, सद्विषयत्वं च शीघ्रोपस्थितम् इति औत्सर्गिक सद्विषयकत्वज्ञानाद् विश्वासः।